आलोक्य शैल उद्धरणादिरूपं शैलोद्धरणादिरूपं प्रभावम् उच्चैः तव प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वाम् अभिमत्य विश्वे त्वामभिमत्य विश्वे नन्दं भवद् जातकम् अन्व अभृच्छन् भवज्जातकमन्वभृच्छन् आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोका विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वभृच्छन् गर्ग उदितः गर्गोदितो निर्गदितः निर्गदितो निजाय वर्गाय तातेन तव प्रभावः पूर्वादिगः त्वयि तु अयि अनुराग एषां पूर्वादिगस्त्वयि अनुराग एषाम् ऐदिष्ट तावद् बहुमानभारः पूर्वादिगस्त्वयि अनुराग एषाम् ऐदिष्ट तावद् बहुमानभार गर्गोदितो निर्गदितो निजाय वर्गाय तातेन तव प्रभाव पूर्वादिगस्त्वयि अनुराग एषाम् ऐदिष्ट तावद् बहुमानभार ततः अवमान उदित तत्त्वबोधः ततोऽवमानोदित तत्त्वबोधः सुरादिराजः सह दिव्यगव्या उवेत्य तुष्टाव सह नष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते तथोऽवमानोदित तत्त्वबोधा सुरादिराजा सह दिव्यगव्या उभेत्य तुष्टाव स नष्टगर्वा स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुदैः त्वां सुरभिः पयोभिः गोविन्दनाम अङ्गितम् अभ्यषिञ्जद ऐरावत उपाहृत दिव्यगङ्गापादोभिः इन्द्रः अभि च जातहर्षः स्नेहस्नुदैस्त्वां सुरभिः पयोभिर्गोविन्दनामाङ्गितमभ्यषिञ्चत् ऐरावतोपाहृत दिव्यगङ्गा पादोभिरिन्द्रोऽभिजजातहर्ष जगत्त्रय ईशे जगत्त्रयेशे त्वयि गोकुल ईशे गोकुलेशे तदाभिषिक्ते
सदि गोपवाडः न केऽपि वैकुण्ठपदे अपि अलभ्यां वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रभेदे भवतः प्रभावात् जगत्त्रयेशे त्वयि गोकुलेशे तदाभिषिक्ते सदि गोपवाड न केऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रभेदे भवद प्रभावात् कदाचिद् अन्तः यमुनं कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतः तम् आनेतुम् अगाः नीतस्तमानेतुमगा पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमगापुरीत्वं तां वारुणीं कारणमर्त्यरूप सत्सम्भ्रमं तेन जलादिवेन प्रभूजितस्त्वं प्रतिगृह्यतादम् उपागतः तत्क्षणम् आत्मगेहम् उपागतस्तत्क्षणमात्मगेहं पिता अवदत् तच्चरितं निजेभ्यः सत्सम्भ्रमं तेन जलादिवेन प्रभूजितस्त्वं प्रतिगृह्यतादम् उपागतस्तत्क्षणमात्मगेहं पितावदत् तच्चरितं निजेभ्यः हरिं विनिश्चित भवन्तमेतान् भवत् पद आलोकनबद्धतृष्णान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तद् दुरापम् अन्यैः त्वम् अदीदृशः तान् दुरापमन्यैस्त्वमदीदृशस्तान् हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वमदीदृशस्तान् स्फुरद पर आनन्दरसप्रवाह स्फुरत्परानन्दरसप्रवाह प्रपूर्ण कैवल्य महापयोधौ चिरं निमग्नाः गलु गोपसङ्काः त्वया एव भूमन् गोपसङ्गास्त्वयैव भूमन् पुनः उद्धृताः ते पुनरुद्धृतास्ते स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्ना गलु गोपसङ्का स्त्वयैव भूमन् पुनरुद्धृतास्ते करबधरवद् एवं
करबदरवत् एवं देव कुत्रावतारे परपदम् अनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामामयेभ्यः करबदरवदेवं देवकुत्रावतारे परपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामामयेभ्यः